ગુડ મોર્નિંગ રન, ગુડ મોર્નિંગ ગાથા. ચલો તો આપણે આજે જે શ્લોક આપણે તૈયાર કરવાના છે, તો ડેડા તમારા માટે એ શ્લોક જે છે ગાશે અને આપણે વચ્ચે વચ્ચે પોઝ કરીશું અને તમારે એની પાછળ રિપીટ કરવાનું છે. ઓકે, તો આપણે ચેપ્ટર 12 એટલે કે ભક્તિયોગના શ્લોક જે છે આપણે તૈયાર કરીશું. રાઈટ? રેડી ગ્રંથ? રેડી ગાથા? ઓકે, ચલો ગ્રેટ. श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः. अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वां पर्युपासते ये चाप्य अक्षरं व्यक्तं तेषां के योगवित्तमाः. ફરીથી. શ્રીમદ્ભગવદ્ગીતા અથ દ્વાદશોऽધ્યાયઃ ભક્તિયોગઃ. અર્જુન ઉવાચ એવં સતતયુક્તાયે ભક્તાસ્ત્વાં पर्युपासते ये चाप्य अक्षरं व्यक्तं तेषां के योगवित्तमाः. श्रीभगवान् उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेताः ते मे युक्ततमा मताः. रिपीट वन्स अगेन. श्री भगवान उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेताः ते मे युक्ततमा मताः. ग्रेट. ये त्वक्षरं निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कुटस्थम् अचलं ध्रुवम्. रिपीट. ये त्वक्षरं निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कुटस्थम् अचलं ध्रुवम्. नाइस. चलो नेक्स्ट. सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. रिपीट. सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. वेरी गुड. नेक्स्ट. क्लेशो अधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भ्रीरवाप्यते. फरीथी एक बार. क्लेशो अधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भ्रीरवाप्यते. वेरी गुड. હવે લાસ્ટ વન. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन माध्यायन्त उपासते. रिपीट.
ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन माध्यायन्त उपासते. વેરી ગુડ. તો આપણે ફરીથી રિપીટ કરતા રહીશું, ડેઈલી બોલીશું અને પ્રિપેર કરીશું. ઓકે, બાય.